अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। लोकसभायाम् अद्य प्रभृति समारभेत केन्द्रीयार्थसङ्कल्पपत्रे चर्चा। सदनयोः राष्ट्रपतेः अभिभाषणगते धन्यवादप्रस्तावे अपि चर्चाक्रमः सूचीबद्धः। महत्वपूर्ण खनिजानां रणनीतिक सहयोगार्थं भारतस्य बलं। संयुक्तराज्यामेरिकादेशे अनेकेषु महत्वपूर्ण खनिजेषु आधृते मन्त्रिस्तरीये उपवेशने डॉ एस जयशंकरः फोर्ज इत्येतस्य उपक्रमाय भारतीयं समर्थनम् अभिव्यक्तवान्। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः सहकारिता क्षेत्रस्य प्रथमस्य भारत टैक्सी इत्येतस्य कुर्यात् शुभारम्भम्। सहकारतः समृद्धेः लक्ष्य दिशि प्रशासनस्य अयमस्ति विशिष्टः उपक्रमः। ईरान संयुक्तराज्य अमेरिका इत्यनयोः मध्ये वार्ता। फेब्रुवरी मासस्य 6 दिनाङ्के ओमान इत्यत्र परमाणु प्रकरण संघर्षकाले वार्ता संवादाय सन्नद्धयोः उभयोः देशयोः सर्वेषां दृष्टिः। भारतदलं दशमवारम् 19 क्रिकेट विश्वचषकस्य अन्त्यक्रीडायै प्राप्तम्। उपान्त्यचक्रस्तरीयक्रीडायाम् अफगानिस्तानदलं 7 स्तोभैः पराभूतम्। फेब्रुवरी मासिके 6 दिनाङ्के इंग्लैंड दलं विरुध्य नियता क्रीडायां भविष्यति भारतम्। संसदः प्रवर्तमाने अर्थसंकल्पनासत्रे अद्य प्रभृति लोकसभायाम् आगामि वित्ताब्दीये केन्द्रीयार्थसङ्कल्पपत्रे चर्चा समारभेत। तत्रैव उभयोः सदनयोः राष्ट्रपतिवर्यायाः अभिभाषणगते धन्यवादप्रस्तावे चर्चा अपि अग्रे प्रसृता भवेत्। उभयोः सदनयोः अद्य प्रश्नकालावधौ विभिन्नमन्त्रालयेभ्यः प्रमुखप्रश्नाः करिष्यन्ते। सहैव शून्यकाले सांसदाः लोकहितसम्बद्धानि प्रकरणानि अपि सदनयोः उपस्थापयेयुः इति। केन्द्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः लोकसभायाम् उक्तवान् यत् भारतेन संयुक्तराज्यामेरिकादेशेन सह व्यापारसन्धौ कृषिदुग्धसदृशसंवेदनशीलक्षेत्रीयहितानां सफलतापूर्वकं रक्षा विहिता। एकवर्षं यावत् प्रचलितसंवादस्य पश्चात् सन्धेः अनेकक्षेत्रेभ्यः अन्तिमं रूपं प्रदत्तं, येन श्रमप्रधान विनिर्माणक्षेत्रेषु विशिष्टलाभः स्यात् इत्येवं हि आशा अस्ति। इन वार्ताओं के दौरान भारतीय पक्ष अपने संवेदनशील क्षेत्रों विशेषकर कृषि और दुग्ध क्षेत्रों के हितों की रक्षा सुनिश्चित करने में सफल रहा है। अमेरिकी पक्ष के भी कुछ ऐसे क्षेत्र थे जो उनके दृष्टिकोण से संवेदनशील थे। लगभग 1 वर्ष तक चले कई दौर के विचार विमर्श के बाद दोनों वार्ताकार दल द्विपक्षीय व्यापार समझौते के कई क्षेत्रों को अंतिम रूप देने में सफल रहे। पीयूष गोयलः संयुक्तराज्यामेरिकादेशेन सह सञ्जातं व्यापारसन्धिं बुधवासरे ऐतिहासिकीम् उद्घोषयन् उक्तवान् यत् एतत् संयुक्तराज्यामेरिकादेशेन अनेकप्रतिस्पर्धिदेशेषु विहितशुल्कात् अल्पमस्ति। अयं सन्धिः भारतीयनिर्यातकेभ्यः तुलनात्मकलाभं दद्यात्। सहैव अयम् ऐतिहासिकसन्धिः उभयदेशयोः सम्बन्धान् सुदृढान् कर्तुम् अथापि 47-अधिक-2000 यावत् विकसितभारतस्य यात्राम् अग्रे वर्धापयितुं महत्वपूर्णः पदक्षेपः अस्ति इति। प्रधानमंत्री जी और अमेरिकी राष्ट्रपति डोनाल्ड ट्रंप ने द्विपक्षीय और अंतर्राष्ट्रीय महत्व के कई मुद्दों पर फोन पर चर्चा की। इसके बाद राष्ट्रपति ट्रंप ने अमेरिका को किए जाने वाले भारतीय निर्यात की दर घटाकर 18% करने की घोषणा की, जिससे अमेरिकी बाजार में भारत की निर्यात प्रतिस्पर्धात्मकता में वृद्धि होगी। यह समझौता भारतीय निर्यातकों को विशेष रूप से
श्रम प्रधान क्षेत्रों और विनिर्माण में महत्वपूर्ण तुलनात्मक लाभ भी प्रदान करता है। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तराज्यामेरिकादेशस्य यात्राक्रमे वाशिङ्ग्टन् डीसी इत्यत्र विदेशमन्त्रिणा मार्को रूबियो इत्यनेन आयोजिते महत्त्वपूर्णखनिजसम्बद्धे मन्त्रिस्तरीयोपवेशने सहभागितां कृतवान्। असौ एक्स इत्याख्ये जनसञ्चारमाध्यमे उपवेशनस्य चित्राणि प्रसारितवान्। मन्त्रिस्तरीये एतस्मिन् उपवेशने विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण महत्त्वपूर्णानां खनिजानाम् आपूर्तिशृङ्खलायाः दृढतायै, स्वच्छोर्जा परिवर्तनार्थम् अथ महत्त्वपूर्णखनिजानां रणनीतिकसहयोगार्थं च वचनविशेषं सबलं प्रतिपादितं। तत्रैव विदेशमन्त्रिणा क्रिटिकल मिनरल्स इत्येतस्य फोर्ज इति पदक्षेपार्थमपि भारतीयं समर्थनम् अभिव्यक्तम्। विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तराज्यामेरिकादेशस्य प्रवासावधौ पेरुदेशस्य विदेशमन्त्रिणं ह्यूगो डिजेला इत्येतम् अमिलत्। मेलनस्य चित्राणि असौ जनसञ्चारमाध्यमेषु प्रकाशितवान् अथ लिखितवान् यत् उभाभ्यां देशाभ्यामपि परस्परं सहयोगवर्धनपरा सहमतिः अभिव्यक्ता इति। एतस्याः एव संयुक्तराज्यामेरिकीयायाः यात्रायाः अवधौ विदेशमन्त्री एस जयशंकरः अनेकेषां देशानां विदेशमन्त्रिणः अपि मिलितवान्। असौ केनडादेशस्य विदेशमन्त्रिपदासीनाम् अनीता आनन्द इत्येतां, पोलेण्ड् देशस्य उपप्रधानमन्त्रिणं विदेशमन्त्रिणं च राडोस्लाव सिकोर्स्की इत्येतम् अथ सिङ्गापुरस्य विदेशमन्त्रिणं विवियन् बालाकृष्णन् इत्येतं चापि अमिलत्। मेलनक्रमस्य चित्राणि असौ एक्स इति जनसञ्चारपटले प्रकाशितवान्। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य नवदिल्लीस्थिते विज्ञानभवने भारतस्य प्रथमस्य सहकारिता क्षेत्रस्य भारत टैक्सी इत्येतस्य शुभारम्भं कुर्यात्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः सहकारतः समृद्धेः लक्ष्यस्य अनुरूपम् अयं शुभारम्भः सहकारिताक्षेत्रस्य दृढीकरणाय, समावेशि नागरिककेन्द्रितगतिशीलतापूर्णसमाधानानां संवर्धनाय प्रशासनस्य विशिष्टः उपलब्धिः स्यात् इति। कार्यक्रमावधौ सहकारिताधृतगतिशीलतापूर्णपारिस्थितिकीतन्त्रे उत्कृष्टयोगदानाय शीर्षस्तरीयाः 6 प्रदर्शनकारिणः सारथिनः सम्मानिताः करिष्यन्ते। अमितशाहः एतेभ्यः संयुक्तप्रमाणपत्रं दद्यात् येन सारथी एव स्वामी इत्येतस्य मूलसिद्धान्तः इतोपि सुदृढः स्यात्। प्रत्येकं सम्मानितसारथिने 5 लक्षरूप्यकात्मकः व्यक्तिगतदुर्घटनाभिरक्षाराशिः, 5 लक्षस्य च पारिवारिकस्वास्थ्याभिरक्षाराशिः प्रदास्यते। यः चालकस्य कल्याणं, दीर्घकालिकसामाजिकसुरक्षां च प्रति भारत टैक्सी इत्येतस्य प्रतिबद्धतां दर्शयति। एतस्मिन् अवसरे संचालनात्मकम् एकीकरणं, आंकिकीयशक्तीकरणं, सुरक्षां, सेवावितरणं च सुदृढं कर्तुं प्रमुखसार्वजनिकैः निजीहितधारकैः च सह नवसन्धिज्ञापनानि अपि स्युः। अवधेयमस्ति यत् भारत टैक्सी इत्येतत् बहुराज्यसहकारिसमिति अधिनियमस्य 2000-2000 अन्तर्गतं पञ्जीकृतं भारतस्य प्रथमं सहकारितानेतृत्वमस्ति। राइडिंग हेलिंग इत्येतत् स्वदेशीपटलमपि अस्ति एतत्, यस्य स्थापना 25-2000 जून मासिके 6 दिनाङ्के अभवत्, यत्र चालकाः सारथी इति सम्बोधनेन उच्यन्ते इति। परीक्षा पे चर्चा इत्येतं कार्यक्रमम् आलक्ष्य भारतीय भाषा समितेः अध्यक्षः चमू कृष्ण शास्त्रीवर्यः स्वकं वक्तव्यं प्रकाशितवान्। असौ उक्तवान् एषः कार्यक्रमः विश्वस्तरे विशिष्टः उपक्रमः अस्ति। एषः न केवलं विद्यार्थिभ्यः अपि तु अभिभावकेभ्यः अपि अत्यन्तम् उपयोगी सिद्ध्यति। प्रधानमन्त्रीवर्यः स्वयं छात्रैः सह संवादं करोति, येन विद्यार्थिनां तदभिभावकानां च परीक्षासम्बद्धः अवसादः न्यूनः भवति इति। परीक्षा के चर्चा का ये जो कार्यक्रम है, ये विश्व में एक यूनिक अनूठा कार्यक्रम है। ये केवल बच्चों के लिए नहीं, छात्रों के लिए केवल नहीं, अभिभावकों को, पेरेंट्स के लिए भी ये बहुत मोटिवेटिंग है। देखिए, स्कूल शिक्षा में 25 करोड़ छात्र हैं, उनके अभिभावक होंगे लगभग 50 करोड़, यानी कुल मिला के 75 करोड़ लोग, दैट इज़ 50% ऑफ द पॉपुलेशन ऑफ इंडिया। वो सब 75 करोड़ लोग
परीक्षा के समय में तनाव में रहते हैं। अब प्रधानमंत्री जी स्वयं छात्रों से, बच्चों से बात करने से न केवल बच्चों का तनाव कम होता है, अभिभावकों का तनाव कम होता है, बल्कि परीक्षा कैसे सम्मुखी करना, ये चैलेंज वो भी, और परीक्षा में कैसे लिखना, और मन को शांत कैसे रखना, और शांत मन से सोचना कैसे, ये सीखते हैं। संयुक्त राज्य अमेरिका देशाभ्यां वर्धमाने संघर्षकाले वार्तायै सहमतिः प्रकटिता। उभयोः देशयोः अधिकारिणः शुक्रवासरे ओमान इत्येतस्य राजधान्यां मस्कट इत्यत्र वार्ताः कुर्युः। यद्यपि वार्तायाः उद्देश्यानि आदाय मतभेदाः सन्ति। ईरान देशस्य कथनमस्ति यत् वार्ता केवलं तस्य परमाणुकार्यक्रमं यावत् सीमिता भविष्यति। अथापि संयुक्तराज्यामेरिकादेशः प्रक्षेपणास्त्रकार्यक्रमक्षेत्रीयसमूहेभ्यः समर्थनं, मानवाधिकारः इत्यादीनि च प्रकरणानि अपि सम्मेलयितुं तत्र इच्छति। एतन्मध्ये राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ उक्तवान् यदि सन्धिः न भवेत् चेत् गम्भीराः परिणामाः सम्भवेयुः इति। अन्ताराष्ट्रियसमुदायाः तावत् अनयोः वार्तासु दृष्टिबद्धाः सन्ति इति। भारतीयं दलं 10वारं अंडर-19 वर्ल्ड कप इत्येतस्य विश्वचषकस्य अन्त्यक्रीडायै तावत् प्रतीक्षारतमस्ति। उपान्त्यचक्रस्तरीयक्रीडायाम् अफगानिस्तानदलं 7 स्तोभैः पराभूतं। फेब्रुवरी मासिके 6 दिनाङ्के च इंग्लैण्ड्दलं विरुध्य नियता क्रीडायां भारतं तत्र स्पर्धेत इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।